हरिः ओं दैव्याय धर्त्रे धर्त्रे दैव्याय धर्त्रे जोष्ट्रे जोष्ट्रे धर्त्रे दैव्याय धर्त्रे जोष्ट्रे धर्त्रे जोष्ट्रे जोष्ट्रे धर्त्रे धर्त्रे जोष्ट्रे देवश्रीर्देवश्रीर्जोष्ट्रे धर्त्रे धर्त्रे जोष्ट्रे देवश्रीः जोष्ट्रे देवश्रीर्देवश्रीर्जोष्ट्रे जोष्ट्रे देवश्रीः श्रीमानाः श्रीमाना देवश्रीर्जोष्ट्रे जोष्ट्रे देवश्रीः श्रीमानाः देवश्रीः श्रीमानाः श्रीमाना देवश्रीर्देवश्रीः श्रीमानाः शतपयाः शतपयाः श्रीमाना देवश्रीर्देवश्रीः श्रीमानाः शतपयाः देवश्रीरिति देवश्रीः श्रीमानाः शतपयाः शतपयाः श्रीमानाः श्रीमानाः शतपयाः श्रीमाना इति श्रीमानाः शतपया इति शतपयाः परिव्रज्य देवा देवाः परिव्रज्य देवा जद्दान् जद्दान् देवाः परिव्रज्य देवा जद्दाम् परिव्रज्येति परिव्रज्य देवा जद्दान् जद्दान् देवा देवा जद्दमायन्नायन् यद्दान् देवा देवा जद्दमायन्ना जद्दमायन्नायन् यद्दान् जद्दमा